हरिः ओम् श्री गुरुभ्यो नमः। श्री आदित्य हृदय स्तोत्रम् न्यासम् अस्य श्री आदित्य हृदय स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः। श्री आदित्यात्मा सूर्य नारायणो देवता सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः ध्यानम् जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमिततापं क्लेशदुःखस्य नाशम् अरुणकिरणगम्यम् आदिमादित्यमूर्तिं सकलभुवनवत्स्यं सकलभुवनवद्यं भास्करं तन्नमामि। अथ आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रदो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीन्द्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस् भगवन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशग तेजस्वी लक्ष्मीभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्माश विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनतः कालः यमशोमो यपाम्पतिः पितरो वसवः सद्याः यस्मिनो मरुतो मनुगुं वायुर्वह्नि प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गः भूषा गभस्तिमान् सुवर्ण सदृशो भानुः सर्वरेता दिवाकरः हरिदश्च सहस्राक्षिः शब्द शब्दैर्मरीचिमान् तिमिरोन्मथनः शम्भुः कष्टामार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरः तपनो भास्करो रविः अग्निगर्भोदितो पुत्रः शङ्खशिशिरनाशनः व्योमनाथ तमोभेद वेति ऋग्यजुर्समपारगः घनवृष्टिरपामित्रः विन्ध्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वे महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमादात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय किमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामी गराभाय वह्नये विश्वकर्मणे
नमसमो नम नमस्तमोऽपि विघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निगोत्रं च फलं चैवाग्निगोत्रिणां वेदाश्चक्रत तवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापस्य कृच्छ्रेषु गान्तारेषु भयेषु त कीर्तयन् पुरुषक्षित् नावसीदति राघव पूजयस्वैवमेकाग्रः देवदेवं जगत्पतिं एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणन्तौ वदिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुरभीतः राघव प्रियदात्मवान् आदित्यं प्रेक्ष्य जग्वातो परं हर्षमवाप्तवान् त्रिराश्चम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मां युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य ऋतोदभवत् अत रविरवतनिरीक्ष रामम् उदितमनः परमं प्रहस्यमानः निशीचरपदी संशय विदित्वा सुरगणमध्यगदो वाचस्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागाम्य ब्रवीन्द्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरेन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं नमस्कृतं पूजयस्य विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषग तेजस्वी लक्ष्मीभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्माश विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदक्कालः यम सोमो ह्यपाम्पतिः पितरो वसवः सद्याः ह्रश्विनो मरुदो मनुः वायुर्वह्नि प्रजा प्राणः ऋदुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गः भूषा गभस्तिमान् सुवर्ण सदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्च सहसाचिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः दष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिरः तपनो भास्करो रविः अग्निगर्भोदिदे पुत्रः शङ्कर शिशिरनाशनः व्योमनाथस्तमो भेदिर्यजुर्सामपारगः धनवृष्टिरपामिद्रः विन्द्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः
कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योति ज्योतिर्गणानां पदये विघ्नाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहसांशः आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रमोदाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामी हरा कराभाय वह्नये विश्वकर्मणे नमस्तमोऽभि निघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष शुद्धेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निगोत्रं च फलं चैवाग्निगोत्रिणाम् वेदाश्च चक्र वेदाश्च चक्रतापश्चैव क्रतूनां बलमेव च यानि कृत्यानि लोकेषु सर्वं येष रविप्रभुः येन मापस्तकृत्सेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमा मेघाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणन्तौ वदिष्यसि एव मुक्त्वा तदागस्त्यः जगाम च यथा गतम् एतत् श्रुत्वा महातेजाः नष्टशोभो भवत्तदा धारयामास सुप्रीतः राघव प्रियतात्मवान् आदित्यं प्रेक्ष्य चक्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य धृतोपभवत् अत रतिरवदन् निरीक्ष रामम् उदितमनाः परमं प्रकृष्यमानः निशिचरपदी संशयौ विदित्वा सुरगणमध्यगतो वचस्वरेतिम् तदो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीन्द्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरेन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्य विभस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिगभस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्द प्रजापतिः महेन्द्रो धनदकालः यम सोमो ह्यपाम्पतिः
पितरो वसवः सद्याः अश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणः ऋदुकर्ता प्रभाकरः आतपीस् आदित्यः सविता सूर्यः अह आदित्यः सविता सूर्यः गः पूषा गवस्तिमान् सुवर्ण सदृशो भानुः सर्वरेता दिवाकरः हिरण्य हरिदश्व सहसार्चिः सप्त सप्तिर्मरेचिमान् तिमिरोन्मतनः शम्भुः त्वष्टा मार्ताण्डांशुमान् हिरण्यगर्भ शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरनाशनग व्योमनाथस्तमो भेदेर्रुक्यजुर्सामपारगः घनविष्टिरपामित्रः विन्द्यवीतिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वे विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमादाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नमः उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे वास्वदे सर्वभक्षाय रौद्राय वपुषे नमः नमोघ्नाय हिमग्नाय शत्रुघ्नाय दुर्दग्नाय देवाय ज्योतिषां पदये नमः तप्तचामी करावाय कण्ठये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष पशत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निगोत्रं च फलं चैवादिगोत्रिणाम् देवाश्च चक्रतवश्चैव क्रतूणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापस्तु कृत्सेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणिदं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणन्तं वदिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथा गतम् एतत् श्रुत्वा महातेजाः नष्टशोभो भवत्तदा धारयामास सुप्रीतः राघव प्रियतात्मवान् आदित्यं प्रेक्ष्य जत्वातो परं हर्षमवात्मवान् त्रिराजभ्य सुचेद्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वदे तस्य धृतोऽभवत् अत रविरवदरीक्षमा रामम् उदितमता मनाः परमं प्रहर्ष्यमाणः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्वरेति
सूर्यं सुन्दरलोकनाथममृतम् वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकसिद्धं स्वयम् इन्द्रादित्य नराधिपं सुरगुरुं त्रैलोक्यशूटामणिं विष्णु ब्रह्म शिवस्वरूपं हृदयं वन्दे सदा भास्करम् भानो भास्कर मार्ताण्ड चण्डार चण्डाश चण्डारशमे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते श्री इति श्रीमद्वाल्मीकिरामायणे युद्धकाण्डे सप्तोत्तरशततम सर्गात्मकम् आदित्यहृदयस्तोत्रं समाप्तम् हरिः ओम्।